বস্তা বস্তা এটি বস্তা। श्री बाबा कर्म समय नवाति होम कर्म आरंभ अमृतं श्लोकमस्तु सर्वेन। हरिं नमः चामुण्डाय नमः। हरिं नमः चण्डिकाय नमः। हरिं नमः ओम असितांग भैरवाय नमः। हरिं नमः गुरु भैरवाय नमः। हरिं नमः चण्ड भैरवाय नमः। हरिं नमः क्रोध भैरवाय नमः। हरिं नमः उन्मत्त भैरवाय नमः। हरिं नमः तार भैरवाय गर्भाय अर्घ्यं स्वाहा। सेनजित अप्सराय अर्घ्यं स्वाहा। मैरावत नागाय अर्घ्यं स्वाहा। क्रतुचक्षाय अर्घ्यं स्वाहा। जर्पाक्षसाय अर्घ्यं स्वाहा। विनता तनयो देव कर्मसाक्षी सुरेश्वर सप्तास्व सप्तरजुश्च अरुणमे प्रसीदतु। कर्मसाक्षिणे विनतानन्दनाय अरुणाय सदा देश। निहर्नि दियो। ओम निहर्नि सर्व यद्मद्यभूतं गतास्तद्भूतप्रदानवश्च ओम ओम ଆଜ୍ଞା। ବ୍ରାହ୍ମଣକୁ ପଠନା ସାଙ୍ଗରେ କିଏ ଆଉ ଯାଉନି। ଏଟା ତୁ ଚିନ୍ତା ଏଇ କଣ ଏଇ ମଣ୍ଡପରେ ପକେଇକି ଯିବ, ମନ୍ଦିର ଚାରିକଡ଼ ସବୁଆଡ଼େ ପକେଇଯିବ ଯା। ଓମ୍ ନମୋ ଭଗବତେ ନୃସିଂହାୟ ପ୍ରଦୀପ୍ତ ସୂର୍ଯ୍ୟ କୋଟି ସହସ୍ର ସମ ତେଜସେ ବରଷ୍ଠାୟ ସ୍ଫୁଟ ବିକଟ ବିକୀର୍ଣ୍ଣ କେଶର ତଥା କଳା ପ୍ରଶୋଭିତ ମହାପ୍ରଭୁ। ସର୍ବମନ୍ତ।